नम शिवाय श्री आदिशङ्कराचार्यकृतं शिवाष्टकं तस्मै नमः परमकारणकारणाय ിപ്പോജലജ്വലിതോചനായലഭൂഷണായ ബ്രഹ്മേന്ദ്ര വിഷു വരദായ ശിവായ ശ്രീമസ്സന്ന ശശി പന്നൂഷണായ ശൈലേന്ദ്രദന ചുമ്പലോചന प्तिहरणाय नमः शिवाय पद्मावदातमणिकुण्डलगोपुरुषाय कृष्णा गरप्रचुरचन्दनचिताय भस्मानुषक्तमिकतोपलमल्लिकाय लीलाब्जकण्ठ स्व ിംഗളജാകുടോത്കറ്റംസ്ളവികുട്ടോത്കട <laughs> ഭൈരവാഘ്രജി दक्षप्रजापतिमहामखनाशनाय क्षिप्रं महातृप्रदानमघातनाय ब्रह्मार्जितोय रसृष्टिघटना परिवर्तनाय रक्षः पिसा जगणसिद्धसमाकुलाय सिद्धो रग्रहगणेन्द्रनिषेविताय सातूलचर्मवसनाय नमः शिवा भस्माङ्गरागकृतरूपमनोहराय सौम्यावदातवनमाश्रितमाश्रिताय गौरीकटाक्षनयनार्थनिरीक्षणाय गोक्षीरधामलाय नम शिवा आदित्यसोमवरुणानिल सेमिताय यज्ञाग्निहोत्र वृप्सामवेदमुनिभिस्तुतिसंयुताय गोपाय गोपनमिताय नमः शिवाय शिवास्तकमिदं पुण्यं ह्यः पठे शिवसंविधा शिवलोकमवाप्नोति शिवेन सह शिवलोकमवाप्नोति शिवे सह मोदयति श्रीदिशङ्कराचार्यकृतं शिवाश्चकं सम्पूर्णम्